எல்ல தூரம் தான் தலைக்கு தான் நன்றி ஓன வாபஸ் பரோது மறுத்தோட அந்த ஜாக நன்றி दृश्यविभूतिवाहन करि ब्रह्माण्डपाण्डोदरी लीलानाटकसूत्रखेलन करि विज्ञानदीपाङ्कुरी श्रीविश्वेश मनःप्रसादन करि काशी पुराधीश्वरी देहि कृपावलम्बन करि माता न शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थम् भिक्षां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरः बान्धवा शिवभक्ताश्च स्वदेशो भुवनत्रयम् अन्वनपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थम् भिक्षान् देहि च पार्वती च पार्वती देवी पिता देवो महेश्वरः बान्धवा शिवभक्ताश्च स्वदेशो भुवनत्रयम् അമ്മ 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 എന്തേ അന്നിടത്താണെ ഹസി എന്തൂര തുമ്പി ഹരസെ